श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीकुलशेखरदिव्यसूरीकृता श्रीमुकुन्तमाला श्रीरङ्गरामानुजमहादेशिकाय नमः श्लोकः श्रीमन्नामप्रोच्य नारायणाख्यं तेन प्रापूर्वाञ्जिदं पापि न पूर्वं वाक्प्रवृत्तानदस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् मज्जन्मनबलमितं मत मधुगैडपारे मत्प्रार्थनीय मदनुग्रगेष मत एव त्वत्प्रत्ययप्रत्यय परिचारग प्रत्यप्रत्यय प्रत्यस्य प्रत्य इति मां नादेन पुरुषोत्तमे त्रिजगता मेकादिपे चेदशा स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित्पुरुषात्मं कतिभयक्रामे समल्बाततं सेवायै मृगयामहे नरमहो वराका वराकावयम् मदनपरिगरस्थितिं मदीये मनसि मुगुन्द पदारविन्दयाम्नि हरनयन कृसानो न कृसोऽसि स्मरसि न चक्रपराक्रमं मुरारे तत्त्वं प्रवाणानि परं परस्मात् मधुक्षरन्दिव सदा पलानि प्रावदय प्राञ्जलिरश्मिजिह्वे नामाणि नारायणगोचराणि इतं शरीरम् परिणामपि पदत्यवस्यं पदत्यवश्यं सलसन्धिजर्जरं किमुषदै क्लिश्यशिमोढदुर्मते निरामयं कृष्णरसायनं पिबारा दिधनो जो विरिञ्जिहि स्तोता वेदस्तव सुरगणो प्रत्यवर्ग प्रसादघा मुक्तिर्माया जगत विगलं दावकी देवकी ते माता लरिबुषुदस्त्वय्य दोन्यन्न जाने। कृष्णो रक्षतु नो जगत्रय गुरुः कृष्णं नमस्यां कृष्णेनामरसत्रवो विनिहताः कृष्णायतुव्यं नमः कृष्णादेव समुद्धितं, जगदितं कृष्णस्य दासोऽस्म्यहं कृष्णे तिष्ठति सर्वमेतदकिलं हे कृष्ण रक्षस्व मां हे कृष्ण रक्षस्व मां तत्त्वं प्रसीद भगवन् गुरुमय्यनादे विष्णो गृभां परमकारुणिक किल संसारसागरनिमनमन् अनन्ददीनम् उत्तर्तुमर्हसि हरेपुरुषोत्तमोषि नमामि नारायण पादपङ्गजं करोमि नारायण भोजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययं स्मरामि नारायण तत्त्वमौव्ययम् अडियेन् रामानुजदासन्